దశకం 2 భగవత్ స్వరూప మాధుర్యం భక్తి మహాత్మ్యం సూర్యస్పర్ధి కిరీటమూర్ధ్వతిలక ప్రోద్భాసి పాలాంతరం కారుణ్యకుల నేత్రమాత్ర హరితోల్లాసం సునాసాపుడం గంధోర్ధ్యాన్మకరాభకుండలయుగం కంఠోజ్వల కౌస్తుభం తద్రూపవనమాల్యహారపడల శ్రీవత్స దీప్రం భజే కేయూరాంగద కంకణోత్తమ మహారత్నాంగులీయాంకిత శ్రీమద్బాహు చతుష్క సంగత గత సంకారి పంకేరుహాం కాంజిత్ కాంజన కాంజిలాంజితలస పీతాంబరాం లంబినీం ఆలంబే విమలాంబుజాదుతిపదా మూర్తిం తవార్తిచిదం యత్రైలోక్యమహీయసోऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिदानतोऽपि मधुरं माधुर्यदुर्यातपि सौन्दर्योत्तरोत्तपि सुन्दरतरं तद्रूप आचरतोऽपि आचर्यं भुवनेन कस्य कुदुकं पुष्णाति विष्णो विभो तत्तादृग्मधुरात्मकं तव वपो सम्प्राप्य सम्बन्मयी सा देवी परामौसका विचिरतरं नास्ते स्वभक्षस्वपि तेन स्यावत कष्टमच्युत विभो तद्रूपमानोऽञ्जका प्रेमस्त्वैरमयात् अचाचलबला चापल्यवार्तोऽभूत् लक्ष्मी सावकरामणीयकस्तु हृतैवेयं परस्त्वेष्वस्तरेति अस्मिन् अन्यत् अपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते एतद्दानगुणानुकीर्तना रसासक्ता हि भक्ता जना केशे सा वसति स्थिरैव दयिता प्रस्तावदत्तादरा एवं भूतमनोज्ञता नवसुधा निष्यन्दसन्दोहनं तद्रूपं परचित्रसायनमयं चेतोहरं शृण्वतां सद्य प्रेरयते मतिं मदयते रोमाञ्चयन्तङ्गकं व्यासिञ्जतपि शीतबाष्पविसरैरानन्दमूर्च्छोद्भवै एवं भूततया हि भक्ताभिहितो योगसायोगाद्वयात् कर्मज्ञानमयात् पुरुषोत्तमतरो योगीश्वरै गीयते सौन्दर्यकरासात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निश्रममेव विश्वपुरुषैर्लभ्य रमावल्लभा निष्कामं नीतस्वधर्मचरणं यत्कर्मयोगाभिधं तद्दूर्येतफलं यदोपनिषदा ज्ञानोपलभ्यं पुनः तत्तव्यक्ततया सुदर्शगमतरं चित्तस्य तस्माद्विभो त्वत्प्रेमात्मका भक्तिरेव सततं स्वादीयसी श्रेयसी अत्यायासकराणि कर्म पडलान्यचार्या निर्निर्मला बोधे भक्तिपदे तदा व्योचितम् आयन्ति किं तावता क्लिष्टां तर्कपदे परं तव वपोर्ब्रह्माख्यमन्ये पुनः चित्राद्रत्वं ऋते विचिन्त बहुभिः सिद्ध्यन्ति जन्मान्तरै तद्भक्तिस्तु कदारसामृतरुधिर्भञ्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीम् अक्लेशता सतन्वती सद्य सिद्ध्यकरी जयत हि विभोस्तैवास्तु मे त्वत्पदा प्रेम प्रौढिरसाद्रता द्रुततरं वादालयादीश्वरा नारायण अखिल गुरु भगवन् नमस्ते सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द।